लेटेस्ट वीडियोस देखने के लिए सब्सक्राइब कीजिए बाल मंडल ओडिशा चैनल और बेल आइकन को प्रेस कीजिए। हरिओम। आप सब लोग जानते हैं कि बापूजी के बच्चे नहीं रहते कच्चे। इसका कई उदाहरण हम पहले भी देखे हैं और आज भी एक देखने जा रहे हैं कि बाल मंडल के बच्चे गुरु गीता की प्रथम अध्याय का कैसे कंठस्थ किए हैं। हरिओम। श्री गुरु गीता विनियोग। ओम अस्य श्री गुरु गीता स्तोत्रमाला मंत्रस्य भगवान सदाशिव ऋषिः विराट छन्दः श्री गुरु परमात्मा देवता हम बीजं सहशक्तिः सोहम कीलकं श्री गुरु कृपा प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथो प्रथमाध्यायः अचिन्त्य व्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार वृत्तये ब्रह्मणे नमः। ऋषय ऊचुः सूत सूत महाप्राज्ञ निगमागमपारग गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहम्। यस्य श्रवणमात्रेण देहि दुःखादिमुच्यते येन मार्गेण मुनयः सर्वज्ञं प्रपेदिरे। यत्प्राप्य न पुनर्जाति नरः संसारबन्धनं तथाविधं परं तत्त्वं वक्तव्यमधुना त्वया। गुह्याद् गुह्यतमं सारं गुरुगीता विशेषतः त्वत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः। इति सम्प्रार्थितः सूतो मुनिसङ्ग्रे मुहुर्मुहुर्कुतूहलेन महता प्रोवाच मधुरं वचः। सूतोवाच शृण्वध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगघ्निं गीतं मातृस्वरूपिणीं। पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पा मन्दिरत्यन्तसुन्दरे व्याघ्राजिने समासीनं सुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित् प्रणम्रवदना शश्वन् नमस्कुर्वन्तमादरात्। दृष्ट्वा विस्मयमापन्ना पार्वती परिपूर्च्छति। पार्वत्योवाच ॐ नमो देवदेवेश परात्पर जगद्गुरो त्वां नमस्कुर्वते भक्त्या सुरासुरनरः सदा। विधि विष्णुमहेन्द्रादो वन्द्यः खलु सदा भवान् नमस्करोषि कस्मै त्वं नमस्काराश्रयः किल। भगवन् सर्वधर्मज्ञो मृतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमम्। इति सम्प्रार्थितः शश्वन् महादेवो महेश्वरः आनन्दभरितः स्वान्ति पार्वतीमिदमब्रवीत्। श्रीमहादेवोवाच न वक्तव्यमिदं देवी रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि तत्। मम रूपासि देवी त्वमतस्तत् कथयामि ते। लोकोपकारकः प्रश्नो न केनापि कृतः पुरा यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्य ते कथितायर्था प्रकाशन्ते महात्मनः। जो गुरुः स शिवः प्रोक्तः यः शिवः स गुरुः स्मृतः। विकल्पं यस्तु कुर्वीत स नरो गुरुतर्पगः। वेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रविद्यादीनि मोहनचाटनादिकं सैव शाक्तागमादीनि अन्यं च बहवो मताः।
अपभ्रंशाः समस्तानां जीवानां भ्रातृचेतसां जपोस्तपो व्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वमभिज्ञाय सर्वं व्यर्थं भवेत् प्रिये गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभार्थं प्रयत्नस्तु कर्तव्यश्च मनीषिणे गूढा विद्या जगन्माया देहश्च ज्ञानसम्भवः विज्ञानं यत्प्रसादेन गुरुशब्देन कथ्यते देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थं वदामि तत् सर्वपापविशुद्धात्मा श्रीगुरौ पादसेवनात् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः गुरौ पादोदकं सम्यक् संसारान्नवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरौ पादोदकं पिबेत् स्वदेशी कसैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशी कसैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुविश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः गुरुसेवा गया प्रोक्ता देहस्यादोक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्तदत्तमनस्ततं गुरुवक्त्रस्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोर्ध्यानं सदा कुर्यात् पुरुषं स्वैरिणीं यथा स्वाश्रमं च स्वजातिं च स्वकृतिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुमेव समाश्रयेत् गुरुवक्त्रस्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोक्यस्फुटवक्तारो देवर्षिपितृमानवः उकारश्चन्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासक्रं ब्रह्म गुरुरेव न संशयः ऋकारश्चन्धकारस्तु ऋकारस्तन्निरोधकृत् अन्धकारविनाशित्वात् गुरोरित्यभिधीयते उकारश्च गुणातीतो रूपातीतो ऋकारकः गुणारूपविहीनत्वाद् गुरोरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारस्ते परं ब्रह्म मायाभ्रान्तिविमोचकं सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुं यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं सः एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुं संसारवृक्षमारूढाः पतन्ति नरकार्णवे यस्तानुद्धरते सर्वान् तस्मै श्रीगुरवे नमः एक एवोपरो बन्धुर्विस्मये समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरवे नमः भवारण्यप्रविष्टस्य दिग्मोहो भ्रान्तचेतसः येन सन्दर्शितः पन्थः तस्मै श्रीगुरवे नमः तापत्रयाग्नितत्त्वानाम् अशान्तं प्राणिनां भुवि गुरोरेव परा गङ्गा तस्मै श्रीगुरवे नमः सप्तसागरपर्यन्तं तीर्थस्नानं फलं तु यद् गुरुपादोपयोविन्द सहस्रांशेन तत्फलं शिवे रुष्टे गुरुस्त्राता गुरोरुष्टेन कश्चन लब्ध्वा कुलगुरुं सम्यक् गुरुमेव समाश्रयेत् गुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतमरूपं च
जो दद्यात् स गुरुः स्मृतः अत्रिनेत्रः शिवः साक्षात् दिवाहुश्च हरिः स्मृतः जो चतुर्वदनो ब्रह्मा श्रीगुरुः कथितः प्रिये देवकिन्नरगन्धर्वा पितृयख्यास्तुतं गुरुः मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं तार्किकाश्चान्धसाश्चैव देवज्ञाकर्मठा प्रिये लौकिकास्ते न जानन्ति गुरुतत्त्वं निराकुलं महङ्कारगर्वेण तपोविद्याबलेन च रमन्त्यो तस्मिन् संसारे घटीयन्तं तथा पुनः जज्ञनोऽपि न मुक्ता स्यो न मुक्ता योगिनस्तथा तापसा अपि न मुक्त्वा गुरुतत्त्वापराङ्मुखा न च मुक्तास्तु गन्धर्वा पितृयख्यास्तु चारणः ऋषयः सिद्धदेवाढ्या गुरुसेवापराङ्मुखा इति श्रीस्कान्दोत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीतायां प्रथमोऽध्यायः।